जय स्वयं ज्योति स्वरूप निष्कल ब्रह्म जय परात्परमूर्ति सदमलानंद जय त्रिविध लिंगांतरंग श्री बसवेश दयमाडु तव चरणकिदो सुप्रभातम्। मंगलम बसवेशाय लोकवन्द्याय मंगलम मंगलम शांतरूपाय लिंगतेजाय मंगलम। सुप्रभातमिदं स्तोत्रं सर्वाभीष्टफलप्रदं मानं नञ्जप्पनाम्नेदं कृतं स्तोत्रं शुभप्रदम्। सुप्रभाते पठे नित्यं भक्तिश्रद्धा प्रपूरितः बसवेश्वर देवस्य कृपां प्राप्नोति मानवः।